वरगुणगणैकास्पदवपुः हताशेषावत्यत्परमपदोऽनङ्मनसयोः अपोमिर्भूमिर्यो नर्तजनदशामादिपुरुषो मनस्तत्पादाब्धे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्यं स्तदादिष्टेन वर्धना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थप्रकाश्यते अथ जगद्वादित्वादिकरणम् जगद्वादित्वात् कौशीतकीनाम् अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदीपे प्रथमाध्यायस्य चतुर्थे पादे षष्ठम् अधिकरणं वाक्यान्वयाधिकरणम्। वाक्यान्वयात् प्रतिज्ञासिद्धेर्लिङ्गमाश्मरथ्यः उत्क्रमिष्यत एवं भावादित्यौडुलोमिः अवस्थितेरिति काशकृत्स्नः इति सूत्रचतुष्टयात्मकम् इदं वाक्यान्वयाधिकरणम्। अत्र बृहदारण्यके मैत्रेयी ब्राह्मणोक्तं वाक्यं विषयः। तत्र उपास्यतया विहितं ब्रह्मा उत पुरुषः इति संशयः। पुरुषेति पूर्वः पक्षः, ब्रह्मैवेति सिद्धान्तः। इत्थञ्च वाक्यविशेषता विशेषे अपि उपास्यतया विहितं ब्रह्मैव न पुरुषः इति सिद्धान्तः अस्मिन् अधिकरणे उपस्थाप्यते। तदिदम् अधिकरणं वाक्यान्वयाधिकरणम्। वाक्ये वाक्यविशेषे अन्वयः परमपुरुषस्य परब्रह्मतत्त्वस्यैव न पुरुषस्य तन्त्रसिद्धस्य सांख्योक्तस्य इति स्थूणालिखनन्यायेनापि उपनिषत्सु ब्रह्मविद्यायां प्रतिपाद्यः परमपुरुष एव इति निश्चीयते। तदत्र आदौ अस्य अधिकरणस्य पारायणं। बृहदारण्यके मैत्रेयी ब्राह्मणे न वा अरे पत्युः कामाय पतिः प्रियो भवति आत्मनस्तु कामाय इत्यारभ्य आत्मा वा अरे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति द्रष्टव्यतया निर्दिष्टः पुरुषः तन्त्रसिद्धः उत परमात्मा इति संशयः। तन्त्रसिद्धः पञ्चविंशक एव इति पूर्वः पक्षः। पतिः जाया पुत्रवित्तमित्रपश्वादिप्रियसम्बन्ध्यात्मा न परमात्मा भवितुमर्हति। स एव हि आत्मा वा अरे द्रष्टव्यः इति प्रतिपाद्यते। राद्धान्तस्तु न पत्यादीनां कामाय पत्यादयः प्रिया भवन्ति आत्मनस्तु कामाय इत्युक्त्वा आत्मा वा अरे द्रष्टव्यः इति निर्दिष्टः आत्मा जीवातिरिक्तः सत्यसङ्कल्पः सर्वज्ञः परमात्मैव यत्सङ्कल्पायत्वं पत्यादीनां स्वसम्बन्धिनः प्रति प्रियत्वं स हि सत्यसङ्कल्पः परमात्मा। आत्मज्ञानेन सर्वज्ञानादयोऽपि वक्ष्यमाणाः परमात्मन्येव सम्भवन्ति। सूत्रार्थस्तु वाक्यस्य कृत्स्नस्य परमात्मन्येव अन्वयात्
द्रष्टव्यतया निर्दिष्टः आत्मा परमात्मैव अमृतत्वस्य तु न आशास्ति वित्तेन आत्मनि खल्वरे दृष्टे श्रुते मते विज्ञाते इदं सर्वं विदितम् इदं सर्वं यदयमात्मा तस्य हवा एतस्य महतो भूतस्य निश्वसितमेतदृग्वेदः एतद्यदृग्वेदः येनेदं सर्वं विजानाति तं केन विजानीयात् इति कृत्स्नस्य वाक्यस्य परमात्मनि अन्वयो दृश्यते एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति इति जीवलिङ्गस्य मतान्तरेण निर्वाहमाह प्रतिज्ञासिद्धेर्लिङ्गमात्ममत्आश्मरथ्यः एकविज्ञाने सर्वविज्ञान प्रतिज्ञासिद्धये जीवस्य परमात्मकार्यतया परस्मादात्मनो अनन्यो जीवः इति जीवशब्देन परमात्मनोभिधानम् इत्याश्मरथ्यमतम् उत्क्रमिष्यत एवं भावादित्यौडुलोमिः परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इति शरीरात् उत्क्रमिष्यतः अस्य जीवस्य परमात्मभावात् जीवशब्देन परमात्मनोभिधानम् इति औडुलोमिराचार्यो मन्यते मेने य आत्मनितिष्ठ अवस्थितेरिति काशकृत्स्नः य आत्मनितिष्ठन् आत्मनोऽन्तरो यमात्मान यस्यात्मा शरीरं सते आत्मान्तर्याम्यमृतः इत्यादिभिः जीवात्मनि अंतरात्मतया परमात्मनः अवस्थितेः जीवात्मशब्दस्य परमात्मनि पर्यवसानात् जीवात्मशब्देन परमात्मनः अभिधानमिति काशकृत्स्नः आचार्यः मन्यते इदमेव सूत्रकाराभिमतम् इत्यवगम्यते त्रयाणाम् अन्योन्यविरोधात् इतः परम् अवचनाच्च इति वाक्यान्वयाधिकरणम् तत्र मैत्रेयी ब्राह्मणे इदं वाक्यं दृग्गोचरं भवति न वा अरे पत्युः कामाय पतिः प्रियो भवति आत्मनस्तु कामाय पतिः प्रियो भवति भार्यायै पत्न्यै पतिः प्रियो भवति पतिः भार्यायै किमर्थं प्रियो भवति इति चेत् तदानीं तत्र उत्तरयति पत्युः कामाय पतिः न प्रियो भवति पत्युः नाम पुरुषस्य कामाय इच्छायै इच्छापूर्त्यै तत्र प्रियो भवति इति तु न योग्यम् अपितु आत्मनस्तु कामाय पतिः प्रियो भवति आत्मनः स्वस्य कामाय स्वस्य इच्छायै स्वस्य इच्छा परिपूर्त्यै पतिः प्रियो भवति
यथा लोकेपि शिक्षकस्य कामाय तत्र शिक्षकस्य कामाय इच्छा परिपूर्त्यै शिष्यः प्रियो न भवति, अपि तु आत्मनस्तु कामाय शिष्यस्य ज्ञानप्राप्तिरूपकामना परिपूर्त्यै एव तत्र आचार्यः शिक्षकः प्रियो भवति। सर्वत्रापि लोके एवमेव दृश्यते। तदेव उपनिषद्वाक्ये वक्ति, अरे पत्युः कामाय पतिः न प्रियो भवति, आत्मनस्तु कामाय इति वक्ति। आत्मा इति चेत् तत्र जीवः स्वस्य कामाय इत्यर्थः इति। परन्तु आचार्याः आत्मनस्तु कामाय इति चेत् परमात्मनस्तु कामाय, तदीयसेवायै, तदीय इच्छा परिपूर्त्यै, तदीय कामनायै, तदीय संकल्पानुगुणं, तदीय संकल्प परिपूर्त्यै परमपुरुषस्य मुखोल्लासाय एव पतिः प्रियो भवति इत्येवं रूपेण अन्वयादिकं कुर्वन्ति। एवमेव कर्तव्यं। तत्र वाक्यं एवञ्च आत्मनस्तु कामाय पतिः प्रियो भवति, जीवात्मनः पुरुषस्य स्वस्य कामाय पतिः प्रियो भवति। तदानीम् अन्ते अतः आत्मा पुरुषः जीवः द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, सः साक्षात्कार्यः। तदर्थं श्रवणमननं कर्तव्यम् इत्येवं रूपेण द्रष्टव्यतया उपदिश्यमानः पुरुषः नाम जीवः इत्येवं रूपेण उपपादनं चलति। तत्र एवं रूपेण उपपादनवेलायाम् आत्मनस्तु कामाय पतिः प्रियो भवति इत्येवं रूपेण उपपादनवेलायां द्रष्टव्यतया उपदिष्टः किं तन्त्रसिद्धः पुरुषः उत परमात्मा इति संशयः भवति। तन्त्रसिद्धः जीवात्मा पंचविंशतितमतत्त्वरूपेण सांख्यैः उपदिश्यमानः जीवः एव खलु, पुरुषः एव खलु। अतः स एव अत्र आत्मशब्देन अभिधीयमानः आत्मनस्तु कामाय पतिप्रियो भवति इत्येवं रूपेण उपदिश्यमानः इति तेषाम् अभिप्रीतिः। कथम् उच्यते इति चेत् पत्युः कामाय पतिः प्रियो भवति, जायायै कामाय पतिः प्रियो भवति, न वा अरे पुत्रस्य कामाय पुत्रः प्रियो भवति, आत्मनस्तु कामाय पुत्रः प्रियो भवति, न वा अरे वित्तस्य कामाय वित्तं प्रियं भवति, आत्मनस्तु कामाय वित्तं प्रियं भवति, न वा अरे मित्रस्य कामाय मित्रं प्रियं भवति, आत्मनस्तु कामाय मित्रं प्रियं भवति, न वा अरे पशोः कामाय पशुः प्रियः भवति, आत्मनस्तु कामाय पशुः प्रियो भवति इति आत्मतृप्त्यै एव पशौ प्रीतिः, पशुविशेषे प्रीतिः, न तु पशोः इच्छापरिपूर्त्यै पशौ प्रीतिः भवति। गवादिपशुषु प्रीतिर्जायते, सा प्रीतिः गवादि पशोः इच्छापरिपूर्त्यै न, अपि तु आत्मनः कामाय स्वस्य इच्छापरिपूर्त्यै एव गवादिपशुषु
इच्छा भवति प्रीतिर्भवति इति तत्र उपपादनं दृश्यते। अतः पतिः जाया पुत्रः वित्तं पशुः इत्यादीनां सम्बन्धः पुरुषे जीवे एव भवति, न तु परमात्मनि। यतोहि संसारमण्डले वित्तपुत्रपश्वादिकं सर्वमपि जीवेन सह एव बद्धलोके सम्बद्धं भवति। ईश्वरेण सह एतेषां कोऽपि सादृशः सम्बन्धः बन्धः नास्ति। अतः एतेषाम् उपपादनात् तत्र उपपाद्यमानः आत्मशब्देन जीव एव, तादृशः जीवः एव अत्र आत्मा वा अरे द्रष्टव्यः इति द्रष्टव्यतया उपदिष्टः इति ज्ञायते। अतः वदन्ति पश्वादिप्रियसम्बन्ध्यात्मा न परमात्मा भवितुमर्हति। पतिः पुत्रः वित्तं जाया पशुः इत्यादि सम्बन्धः परमात्मनि न भवन्ति, जीवात्मनि एव भवति। अतः अत्र उच्यमानः जीव एव पुरुष एव आत्मा वा अरे द्रष्टव्यः इत्यनेनापि उच्यमानः जीव एव न परमात्मा इति स्पष्टरूपेण ज्ञायते इत्युपपादयन्ति। अतः वदन्ति स एव हि आत्मा वा अरे द्रष्टव्यः इति प्रतिपाद्यते। राद्धान्तस्तु न पत्यादीनां कामाय पत्यादयः प्रिया भवन्ति। पत्यादीनां कामाय पत्यादयः न प्रिया भवन्ति। आत्मनस्तु कामाय पत्यादयः प्रिया भवन्ति इत्युक्त्वा आत्मा वा अरे द्रष्टव्यः इति निर्दिष्टः आत्मा जीवातिरिक्तः परमात्मा एव। कः? सत्यसङ्कल्पः परमात्मा, सर्वज्ञः परमात्मा। यत्सङ्कल्पायत्वं पत्यादीनां स्वसम्बन्धिनः प्रतिप्रियत्वं नाम कोऽर्थः? संसारमण्डलेपि पत्नी पुत्र जाया वित्त पश्वादिषु परमात्माधीनमेव प्रियत्वं भवति। नाम मत्कृते वित्ते पशौ वा प्रीतिर्भवति चेत् सा प्रीतिः आत्मनः कामाय न, आत्मनः परमात्मनः कामाय। अतः परमात्मनः कामाय एव पत्यादिषु दारादिषु वित्तादिषु प्रीतिः। अतः स्वसम्बन्धिनः प्रतिप्रियत्वमपि परमात्मायत्तं परमात्माधीनम् इत्येतदर्थम् उपपादयितुमेव अत्र आत्मनस्तु कामाय पतिः प्रियो भवति इत्युक्तं। परमात्मनस्तु कामाय पतिः प्रियो भवति, परमात्मनस्तु कामाय वित्तं प्रियं भवति, परमात्मनस्तु कामाय जाया प्रिया भवति, परमात्मनस्तु कामाय पुत्रः प्रियो भवति। यावत्पर्यन्तं परमपुरुषसेवादिकं न तावत्पर्यन्तं एतेषु प्रीतिरेव न भवेदित्यर्थः। नाम भगवदधीनमेव एतत् प्रीत्यादिकमपि। भगवदायत्तम् आयत्ता प्रीतिः, भगवत्प्रयोजना प्रीतिः इत्यर्थः। अतः आत्मनस्तु कामाय इति स्वसम्बन्धिनः परिप्रियत्वमपि परमात्मायत्तम् इति उपपादयितुमेव अत्र आत्माधीनम् एतत् सर्वं प्रियम्
इत्युपपादितम् आत्मनस्तु कामाय इति। स च आत्मा कः? सत्यसङ्कल्पः परमात्मा। अतः तत् कथं ज्ञायते इति चेत् आत्मज्ञानेन सर्वं ज्ञातं भवति इति च अग्रे उपपादयति। अत्रैव बृहदारण्यके यद् अतः वाक्यस्य सर्वस्यापि परमात्मनि एव अन्वयात् अत्र आत्मशब्देन उपपाद्यमानः न तन्त्रसिद्धः पुरुषः जीवः प्रत्युत परमात्मा। कथं? वाक्यस्य कृत्स्नस्य परमात्मन्येव अन्वयात् कृत्स्नस्य उपनिषद्गतस्य एतद्विद्यान्तर्गतस्य सर्वस्य वाक्यस्य परमात्मनि अन्वयात् अत्र आत्मा वा अरे द्रष्टव्यः अरे इति सम्बोध्य अयम् आत्मा द्रष्टव्यः। यो हि आत्मा अस्माकं सम्बन्धिनां प्रियेष्वपि अधीनरूपेण वर्तते, प्रियेष्वपि कारणरूपेण वर्तते। अतः स्पष्टयति द्रष्टव्यतया निर्दिष्टः आत्मा परमात्मैव। कथं? वाक्येषु अन्यत्र सर्वत्रापि अन्वयात्। अमृतत्वस्य तु न नाशास्ति वित्तेन। अमृतत्वस्य तु अमृतशब्दवाच्यस्य परमपुरुषस्य आत्मनः वित्तेन यद् आशा न अस्ति। वित्तेन आशादिकं तेन न भवति इति स्पष्टयति। एवञ्च आत्मनि खल्वरे दृष्टे श्रुते मते विज्ञाते आत्मतत्त्वं ज्ञातं चेत् सर्वं विदितं भवति इति वदति। इदं सर्वम् इत्येवं रूपेण सम्पूर्णं प्रपञ्चं प्रदर्श्य इदमः प्रत्यक्षगतं पुरतः विद्यमानम् इदं निखिलं प्रपञ्चमेव विदितं भवति। आत्मनि विज्ञाते, आत्मनि मते, आत्मनि ज्ञाते ज्ञानविषयरूपेण मननविषयरूपेण यद् श्रवणविषयरूपेण दर्शनविषयरूपेण आत्मा साक्षात्कारविषयरूपेण अभवत् चेत् सर्वमिदं सम्पूर्णं प्रपञ्चं विदितं भवति इति तु आत्मशब्देन परमात्मनः एव उपपादनं प्रकरणेऽस्मिन् सर्वत्रापि क्रियते। न केवलं तावदेव इदं सर्वं यदयमात्मा इदं सर्वमपि यत् तत्र पूर्वम् उपपादितं खलु आत्मशब्देन तदेव यदयमात्मा इत्येवं रूपेण उपपादयति। तस्य वा एतस्य महतो भूतस्य तस्य आत्मनः परस्तादेव सः आत्मा कः? महाभूतरूपेण विद्यमानः सम्पूर्णम् उच्चावचरूपं प्रपञ्चमपि निखिलं तदेव। तस्मादेव परस्मात् ब्रह्मणः मुखादेव एतत् निश्वासरूपेण आगतं। किं? वेदचतुष्टयम्। अतएव उपपादयति निश्वसितमेतद्यद्-ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः इति वेदचतुष्टयमपि तस्य निश्वासरूपमिदमात्मनः इत्युपपादयति। तस्य आत्मनः इति चेत् परमात्मनः। इदं सम्पूर्णं परमात्मप्रकरणं परमात्मनः एव उपपादनं। येनेदं सर्वं विजानाति तं केन विजानीयात्। येनेदं सर्वं विजानाति सर्वं येन विजानाति तं
परमपुरुषम् आत्मानं केन विजानीयात् चेत् अनेनैव विजानीयात्। यदा च आत्मतत्त्वं ज्ञातं भवति तदानीम् इदं सर्वमपि विज्ञातं भवति इति हि कृत्स्नस्य वाक्यस्य परमात्मनि एव अन्वयः। एवं वाक्यानां परमात्मनि एव सर्वत्रापि अन्वयात् अत्रापि इदं वाक्यं परमात्मनि एव अन्वितं भवति। किं वाक्यम्? आत्मा वा अरे द्रष्टव्यः इत्यादिना उपपाद्यमानम् इदं वाक्यमपि। तर्हि आत्मा द्रष्टव्यः इति चेत् जीवः न, अपि तु परमात्मा द्रष्टव्यः, साक्षात्कार्यः। तदर्थं श्रवणं मननं निदिध्यासनादिकम् अपेक्षितम्। श्रवणमनननिदिध्यासनपुरस्सरमेव सः परमात्मा द्रष्टव्यः। कः परमात्मा? स एव। न वा अरे पत्युः कामाय पतिः प्रियो भवति, आत्मनस्तु कामाय पतिः प्रियो भवति इत्यादिना आत्मनः परमात्मनः कामाय पतिः प्रियो भवति, परमात्मनः कामाय जाया प्रिया भवति, परमात्मनः परमपुरुषस्य कामाय वित्तं प्रियं भवति, परमपुरुषस्य कामाय पशुः प्रियो भवति। नाम तस्य परमपुरुषस्य परमात्मनः संकल्पाधीनमेव इदं सर्वमपि प्रियत्वम्। तत्सम्बन्धिनः स्वसम्बन्धिनः पतिप्रियत्वमपि भगवत्सङ्कल्पायत्तं स हि सत्यसङ्कल्पः परमात्मा, सः द्रष्टव्यः। अतः सर्वस्यापि परमात्मनि एव, सर्वस्यापि वाक्यस्य परमात्मनि एव अन्वयात् अत्रापि द्रष्टव्यतया उच्यमानः तन्तसिद्धः पुरुषः न, अपि तु परमात्मा। परन्तु एकत्र वाक्यं एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति इत्यस्ति खलु। न प्रेत्य संविज्ञास्ति। भूतेभ्यः समुत्थाय तान्येवानुविनश्यति। पाञ्चभौतिकं प्रकृतिः तस्मादुत्तिष्ठति, विस्तारो भवति, तस्मिन्नेव लीनं भवति इति खलु वाक्यं वक्ति श्रुतिवाक्यम्। इति तत्र जीवलिङ्गस्य मतान्तरेण निर्वाहमाः। तान्येवानुविनश्यति, एषः जीवः एतेभ्यः भूतेभ्यः उत्थितो भवति, तस्मिन्नेव लीनो भवति। यथा गोमयं तस्मात् वृश्चिकः उत्पन्नो भवति, पुनः तत्रैव इतस्ततः पृथिव्यादिषु मृत्तिकादिषु लीनं भवति। प्रसिद्धोऽपि सः गोमयवृश्चिकन्यायः अपि। अतः जीवलिङ्गस्य दर्शनात् श्रुतौ अपि पुरुषशब्द आत्मशब्देन उच्यमानः जीवः इत्येव किमर्थं न स्यात् इत्येवं रूपेण पुनः आक्षेपे सति उच्यते। तत्र आश्मरथेः आचार्यस्य एकं मतम्, औडुलोमेः अपरः अभिप्रायः। अन्ततो गत्वा काशकृत्स्नमहर्षेः सिद्धान्तसम्मतः अपरः उत्तमः अभिप्रायविशेषः। तत्त्रयमपि संगृह्य काशकृत्स्नमतं स्वमतमिव उपपादयति बादरायणः स्वसूत्रे। तदत्र उपपादयति, निर्वाहं मतान्तरेणापि दर्शयति। जीवलिङ्गस्य दर्शनात् तस्य निर्वाहं भिन्न भिन्न ऋषीणां मतमनुसृत्यापि उपपाद्य दर्शयति। पश्यन्तु, एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा वर्तते,
अतः तदनुगुणत्वेन रूपेण एतेभ्यो भूतेभ्यो समुत्थाय तान्येवानुविनश्यति इत्येवं रूपेण उपपादयति। एकविज्ञानेन सर्वविज्ञानं तत्सर्वविज्ञानप्रतिज्ञा साधिता भवेत् खलु। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा सिद्धये जीवस्य परमात्मकार्यतया, जीवोऽपि परमात्मनः कार्यरूप एव। एषः जीवः अपि एतेभ्यः उत्थाय तान्येवानुविनश्यति, तस्मिन्नेव विनाशं प्राप्नोति, परमात्मनि एव लीनो भवति। यथा अहम् एकं घटादिकम् उत्पाद्य तस्यामेव मृत्तिकायां पुनः विलीनं करोमि, सिकतादिषु भवनादिकं विनिर्माय यथा बालः सिकतास्वेव लीनं करोति, तद्वत् एतेभ्यः भूतेभ्यः समुत्थाय तान्येवानुविनश्यति। एकविज्ञानेन सर्वे, सः स्वयमेव बहु भवति, स्वस्मिन्नेव लीनमपि भवति। अतः जीवस्य परमात्मकार्यतया परस्मादात्मनो अनन्यः जीवः। अयं जीवः अपि परमात्मापेक्षया भिन्नः नास्ति, जीवोऽपि परमात्मकार्ये एव। यतोहि स्वयमेव अहं बहु भवामि इति अवोचत्, बहु भूत्वा स्वयमपि बहु भवति, बहु भवति जीवरूपेण, जीवाः अपि बहवः भवन्ति। अतः जीवानां बहुत्वम् इति चेत् परमात्मनः एव बहुत्वम्। यद् जीवशब्देनापि परमात्मनः एव अभिधानम् इति आश्मरथिः आचार्यः मन्यते। अतः एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति इत्येवं रूपेण उपपादितम्। परन्तु आश्मरथ्यः आचार्यः अपररीत्या वदति, उत्क्रमिष्यत। कुत्र? परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते। यदा च अयं जीवः एतस्मात् प्रपञ्चात् निर्गच्छति, मुक्तो भवति, परमपुरुषलोकमधिगच्छति, तदानीं स्वकीयेन रूपेण इव अवतिष्ठते। यथा परमपुरुषः गुणाष्टकविशिष्टः तथा अयमपि गुणाष्टकविशिष्टः भवति। सत्यकामः सत्यसङ्कल्पः इत्यादिना गुणाष्टकविशिष्टः, विजरो विमुक्तिर्विशोको विजिघत्सो पिपासः सत्यकामः सत्यसङ्कल्पः इत्याद्युक्तरीत्या स्वेन रूपेण अभिनिष्पद्यते इति परमपुरुषभावेनैव तिष्ठति इत्युक्तम्। अतः अत्र एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति इत्यत्र जीवभावेन परमपुरुषस्यैव अभिधानम्। जीवः परमात्मापेक्षया भिन्नः नास्ति। परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इति शरीरात् उत्क्रमिष्यतः अस्य जीवस्य परमात्मभावात् जीवः उत्क्रान्तो भवति, परमपुरुषलोकं भवति, तत्समानो भवति, तद्वदेव शङ्खचक्रादिचिह्नः अपि भवति, स्वस्वरूपेण आविष्कृतो भवति, दिव्यशरीरो भवति, गुणाष्टकविशिष्टो भवति। अतः परमात्मभावमेव प्राप्नोति। जीवशब्देन परमात्मभावात् जीवशब्देन परमात्मनः एव अभिधानम्। अतः च परमात्मनः अभिधानम् इति औडुलोमिः आचार्यो मन्यते। नाम एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति इति जीवशब्देनापि परमात्मनः एव अत्र अभिधानम् इति किमर्थं न स्यात् इति औडुलोमिः आचार्यः मेने। परन्तु काशकृत्स्नः अवस्थितेः जीवस्य अन्तः अपि
परमात्मनः एव अवस्थितेः जीवशब्देनापि परमात्मनः अभिधानम् कथं य आत्मनि तिष्ठन् आत्मनोऽन्तरो यामात्मानवेद यस्य आत्मा शरीरम् आत्मनि तिष्ठति आत्मनः अन्तः तिष्ठति तस्य नियमनं करोति चेदपि सः आत्मा तु न जानाति सः नियमनं कुर्वन् वर्तते इति उपादेशं कुर्मः चेदपि किञ्चित् क्षणं तत् मनसि तिष्ठति द्वितीयक्षणे अपगच्छति परमात्मा मम नियमनं करोति स्वयमेव स्वतन्त्रः इत्येवं रूपेणैव भावयति क्षणान्तरे तत् सा विस्मृतिः समायाति परन्तु नियमनकर्ता तु स एव जीवात्मनि अंतरात्मनया परमात्मनः एव अवस्थितेः परमात्मा एव वर्तते अतः जीवात्मशब्दस्य परमात्मनि पर्यवसानम् एवञ्च जीवात्मशब्देनापि परमात्मनः एव अभिधानम् इत्येवं रूपेण विद्यमानत्वात् जीवलिङ्गमपि इदं वाक्यं परमात्मनः एव लिङ्गं भवति न तु जीवस्य इति आत्मशब्दस्य परमात्मनि पर्यवसानं तस्मिन्नपि परमात्मनः एव विद्यमानत्वात् मुख्यवृत्त्या तस्यैव विद्यमानत्वात् इति काशकृत्स्नः मन्यते तस्यैव सिद्धान्तरूपेण अन्तिमरूपेण उपपादनात् एष एव अभिप्रायः बादरायणसम्मतः इति ज्ञायते जीवात्मशब्देन परमात्मनः अभिधानम् इति काशकृत्स्नः आचार्यो मन्यते इदमेव सूत्रकाराभिमतं बादरायणाभिमतं व्यासाभिमतं कथं त्रयाणाम् अन्योन्यविरोधात् यद् परस्परं भिन्नभिन्नरूपेण विद्यमानत्वात् एतेषां त्रयाणां मध्ये एकस्यैव ग्रहणं कर्तव्यम् अन्ततः काशकृत्स्नस्य एव उपपादनं कृतं काशकृत्स्नस्य अभिप्रायानन्तरम् अपरः अभिप्रायः स्वकीयः इत्येवं रूपेण कोऽपि न प्रदर्शितः अतः अन्तिमः सः अभिप्रायः एव तदीयः अभिप्रायः बादरायणाभिप्रायः व्यासाभिप्रायः इति ज्ञायते इतः परम् अवचनाच्च इतः परम् अन्यस्य वचनस्य अनुक्तत्वादपि हेतोः स्वाभिप्रायस्य अन्यस्य कस्यापि अप्रकाशितत्वादपि हेतोः अयमेव अभिप्रायः काशकृत्स्नाभिप्रायः एव बादरायणसम्मतः सूत्रकाराभिमतः इत्यपि ज्ञायते अतः तस्मिन्नपि जीवात्मनि अपि परमात्मनः एव मुख्यरूपेण अवस्थितेः जीवशब्देनापि परमात्मनः एव उपपादनम् अतः अत्र आत्मा वा अरे द्रष्टव्यः इत्यत्रापि द्रष्टव्यतया उपदिश्यमानः तन्त्रसिद्धः पुरुषः न प्रत्युत परमात्मैव सिद्धान्तसम्मतः वेदान्तोदितः परमपुरुषः एव अत्र द्रष्टव्यतया उपदिष्टः इति स्थूलालिखनन्यायेन सुस्पष्टरूपेण परमपुरुषस्यैव अभिधानं न तु तन्त्रादिसिद्ध पञ्चविंशकपुरुषस्य जीवस्य जीवविशेषस्य वा उपनिषत्सु प्रतिपादनम् इत्यभिप्रायः वाक्यान्वयात् प्रतिज्ञासिद्धेर्लिङ्गमाश्मरथ्यः उत्क्रमिष्यत एवं भावादित्यौडुलोमिः अवस्थितेरिति काशकृत्स्नः इति सूत्रचतुष्टयात्मकम् इदं वाक्यान्वयाधिकरणं सम्पूर्णम् श्रीमते रामानुजाय नमः तदग्रे अन्तिमम् अधिकरणं प्रकृत्यधिकरणं तदग्रिमे वर्गे आलोकयामः।